भगवद्गीते अध्यायनालकु ज्ञानकर्मसंन्यासयोग वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं श्रीकृष्णौ वन्दे जगद्गुरुं ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता हत चतुर्थोऽध्यायः श्रीभगवानुवाच इमौ विवस्वते योगम् प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह कवे ब्रवीत् एवं परम्पराप्राप्त इमं राजर्षयो विदुः सकालेनेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतदुत्तमम् अर्जुन उवाच अफरम भवतो जन्म परं जन्म विवस्वतः कथमे तद्विजानीयं स्वमादो प्रोक्तवानिति श्री भगवानुवाच बहुनिमेउवेतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्तपरन्तपोऽपि सन्नौ व्ययात्मा भूतानामेश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य निर्भवती भारत अभ्युत्थनम से तदात्म परित्राणाय हम परणा साधूना विनाशा चुष्कृता धर्म संभवामी युगे युगे, युगे। जन्म च मे दिव्यम् एव यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामुपाश्रिताः बहवो ज्ञानतपसा पूतामद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः सर्वशः काङ्क्षन्तः कर्मणां सिद्धि यजन्त इह देवताः क्षिप्रम ही मनुषे लोके सिद्धिर्भवति कर्म चातुर्वर्ण्यम मैं सृष्ट गुणकर्म तस्य कर्तारमपि मौ विध्यकर्तारमव्यय न मं कर्मा लिंपति न इति मायोभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात्त्वं पूर्वैः पूर्वतरङ्कृतम् किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्मयः पश्येद् अकर्मणि च कर्मयः स बुद्धिमान्मनुष्येषु सयुक्तः कृत्स्नकर्म यस्य सर्वे समरम्भाकमसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणन्तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलसङ्गनित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशिर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्भिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मु मुक्तस्य ज्ञानावस्थितचेत्तसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नो ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञै योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञै यज्ञेनैवोपजुह्वति श्रोत्रादीनिन्द्रियाण्यन्ने संयमाग्निषु जुह्वति शब्दादीन्विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम् आत्मसंयमयोगाग्नो जिह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञाय योगयज्ञास्तथा परे स्वाध्यायायज्ञानयज्ञश्च यतयसंषितौव्रतः तो अपाने जुह्वति प्राणम् प्राणे पानं तथा परे प्राणापानगते रुद््वा प्राणायाम परायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञवेदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यग... यान्ति ब्रह्मसनातनम् आयोल्लोकस्य यज्ञस्य कुतोऽन्य कुरु एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विदितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञाजिज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थज्ञाने परिसमाप्यते तद्विद्धिप्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानेनस्तत्त्वदर्शिनः यज्ज्ञात्वा न पुनर्मोहम् एवै यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्षस्यात्मन्यतो मयि अपि चेदसि पापेभ्य सर्वेभ्य पापकृतमः सर्वं ज्ञानप्लवेनैव वृजिनं संतृष्यसि यथैधासि समिद्धोग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्नि तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं कालेनात्मनि विन्दति श्रद्धावाल्लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाशदधानश्च संशयात्मा विनश्यति नायुल्लोकोऽस्ति न ना परो न सुखं संशयात्मनः योगसन्निस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तं कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतम् उत्सञ्ज्ञानासिनात्मनः चित्वैनं संशयै योगम् भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे